श्री सच्चिदानन्द सद्गुरो साईनाथ तुम्हारा जदी जय जय आरती सर्वभाव कौतराता I'll be सा गुरुवा

रो यज्ञा सकलपरसमय नारायणाय कृतमर वयादे अशुरं गृमरम नारायणं कृष्णरामाधरं वासुदे हरे श्रीधरमधरं गोबे कामलभ जनगेनाय रम राम हरे हरे राम तुला कसेरे नावे अनन्दा तुला कसेरे न भावे अनन्दा मुहारा तिरेशे सखाता नमस्कार साष्टाङ्गीतायि नाथा पुरावे मणि न भावे पुरावे

प्रयागा पद न होता ना नमस्कार सास्ता जसनाथा तुझा जा पदा पारो पवाले सदा कर स्वरूपे मेला करेरा सक्रे

Come on,

i

नभस्वा प्रभावम् अहं भावहेन प्रसन्नात्मभावम् न मामेश्वरं सहंसाथम् सतं वे श्रमा राममेवा वि रामम्

ुणा सर्वा से प्रदान युजमत्दरज प्रभाव तुला दाता प्रियंगाक्ष सद्या शरणाजलिपुट सम्राट को तो प्रभो श्रीमस्सायि परेश पाद कमलाय मम सायिरूप धर राघवो भक्तकाम विबुद ध्रुवम् प्रभो माययोपहत चत्त शुद्धये चिन्तयामि शरत् सुधांशो प्रतिमं प्रकाश कृपाद तव सायनाथ त्वदीयपादा शमास्मितानां स्वच्छाय याता तमपा करोतु उपासनादये उपासना वत सायिनाथ समये रमयोपासृत स्व रमे मनोमे तव पालयुगमे ृङ्गो यथाव्य मकरन्दः अनेन जलमानितपापसंशयो भवेद् भवत्पा दशरोदर्शनाय क्षमस्व सर्वान पराधपुञ्जकाय प्रसेदशाय सद्गुरोदयानिधे श्री सायिनाथ

पात्रुव रुस मम प्रिया पिका मदवरे पितास मम प्रिया प्रिय स्वतात्म

ग्रावाव <Gã entender>

ਮਾਣ ਹੈ ਰਸੋਤ ਧਰੁਣਾ ਵਿਰਾਖ ਤੇ ਤੇ ਖਾਸ ਕੋਰਾ यजंद्रेवा स्थान धर्मा सन्क महिमा न स चंद्र युवे साध्या सन्ध देवा ओ राज्य प्रसंहसा ने नमो वये श्रमणा महेश वै हा कामेश्वरो वै श्रवणो दधा गो राज वै श्रवणाय महाराजाय नमः महार। ॐ स्वस्ते काम राज्यो ज स्वराज्यं वै राज्य परमे பர சார் தேஷோ விகேதோ மருத பரவேஷ மருதா ஆக विशवेदेवा सभा सदै श्री नारायण वासुदेवा यस चिदान सर्वो साय ना महाराज के कर चरण कुकृत कायजम करम जमुआवा श्रवर नय